अथ सूर्य पद्धति प्रारंभ पूर्वकृत्यम कृत्वा पुरस्रण दिवसे ब्राह्मे मुहूर्ते चौथाय प्रातस्मरण कुरिया अथ सूर्य प्रातस्मरण ओम प्रातस्मरामि खलु तत् रूपम् हि मण्डलमृचोथतनुर्यजूंषि सामानि किरणाः प्रभवादिहेतुम् ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपम् प्रादर्नमामितरणिम् तनुवाङ्मनोभिर् ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितम् च वृष्टिप्रमोचनविनिग्रहेतुभूतम् त्रैलोक्यपालनपरम् त्रिगुणात्मकम् च पातर्भजामि सवितारमनन्तशक्तिम् पापौघ ृभयरोगहरम् परम् च तम् सर्वलोककलनात्मककालमूर्तिम् गोकण्ठबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानोः प्रातः प्रातः पठेत् तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात् इति प्रातस्मरणम् कृत्वा शौचादिकम् विधाय स्नानम् च कुर्यात् ततः पूजागृहमागत्य नित्यनैमित्तिकम् विधाय स्वासने प्राङ्मुख उपविश्य भूतशुद्धि प्राणप्रतिष्ठा अन्तर्मात्रिका बहिर्मात्रिका सृष्टिस्थितिसंहारमात्रिकान्यासम् च कृत्वा प्रयोगोक्तन्यासादिकम् च कुर्यात् ततो वामभागे श्रीगुरुभ्यो नमः दक्षिणे गणपतये नमः मध्ये श्रेष्ठदेवतायै नमः इति नत्वा पीठपूजाम् कुर्यात् तद्यथा पीठादौ रचिते सर्वतो भद्रमण्डले सूर्यमण्डले वा मध्यभागे ओम मम मंडूकाय नम ओं कंकाद्रा नम ओं अं आधारशक्त नम ओं कूर्माय नम ओं अं अनंताय नम ओं प्रीं पृथिव्य नम ओं क्षी क्षीरसागराय नम ॐ रं रत्नद्वीपाय नमः ॐ रं रत्नमण्डपाय नमः ॐ कं कल्पवृक्षाय नमः ॐ रं रत्नवेदिकायै नमः ॐ रं रत्नसिंहासनाय नमः आग्नेय्याम् ॐ धं धर्माय नमः नैऋत्याम् ॐ ग्यां ज्ञानाय नमः वायव्ये ॐ वैं वैराग्याय नमः ऐशान्ये ॐ ऐं ऐश्वर्याय नमः पूर्वे ॐ अम् अधर्माय नमः दक्षिणे ॐ अम् अज्ञानाय नमः पश्चिमे ॐ अम् अवैराग्याय नमः उत्तरे ॐ अम् अनैश्वर्याय नमः पुनः पीठमध्ये ॐ आम् आनन्दगन्धाय नमः ओम सम सम्बिन्नालय नमः ओम सम सर्वतत्वकमलासनाय नमः ओम प्रम प्रकृतिमय पत्रेभ्यो नमः ओम बिम्बिकारमय केशरेभ्यो नमः ओम पम पंचाशतवर्णाड्ढ्य कर्णिकाभ्यो नमः ओम अम अर्कमंडलाय द्वादशकलात्मने नमः इति मंडूकादि सूर्यमण्डलाय द्वादशकलात्मने इत्यन्तम् पीठदेवताः सम्पूज्य प्रयोगोक्तनवपीठशक्तीः पूजयेत् ततः शङ्खस्थाने ताम्रपात्रम् घण्टाम् च सर्वदेवोपयोगिपद्धतिमार्गेण संस्थाप्य गन्धाक्षितपुष्पादींश्च पूजोपकरणार्थम् स्वदक्षिणपार्श्वे निधाय मूलेन नमः इति जलेन सम्प्रोक्ष्य जलार्थे बृहत्पात्रम् व्यजनम् छत्रादर्शचामराणि च चा। स्वभामे स्थापयेत् ततः स्वर्णादिनिर्मितम् यन्त्रम् मूर्तिम् वा ताम्रपात्रे निधाय घृतेनाभ्यज्य तदुपरि दुग्धधाराम् जलधाराम् च दत्त्वा स्वच्छवस्त्रेण संशोष्य आसनमन्त्रेण पुष्पाद्यासनं दत्त्वा पीठमध्ये संस्थाप्य देशकालौ स्मृत्वा मम श्रीसूर्यनारायणनूतनयन्त्रे मूर्तौ वा प्राणप्रतिष्ठां करिष्ये इति सङ्कल्प्य प्रतिष्ठां कुर्यात् तद्यथा ॐ अस्य श्रीप्राणप्रतिष्ठामन्त्रस्य ब्रह्मविष्णुमहेश्वरारिषयः ऋग्यजुःसामानिच्छन्दांसि क्रियामयवपुः प्राणाख्या देवता आं बीजं ह्रीं शक्तिः क्रौं कीलकम् अस्य नूतनयन्त्रे मूर्तौ वा प्राणप्रतिष्ठापने विनियोगः इति जलं क्षिप्त्वा करेण आच्छाद्य ॐ आं ह्रीं क्रौं यम रम लम बम शम सम सम हम हम सह सो हम अस्य सूर्य नारायण सपरिवार इंद्रस्य प्राणा यह प्राणा हा पुनः ओम आम रीम क्रोम यम रम लम बम शम शम सम हम हम सह सो हम अस्य सूर्य नारायण सपरिवार इंद्रस्य जीव यह स्थिता हा पुनः ॐ आं ह्रीं क्रौं यं रं लं बं शं शं षं हं हंसः सोऽहम् अस्य सूर्यनारायणसपरिवारयन्त्रस्य सर्वेन्द्रियाणि इह स्थितानि पुनः ॐ आं ह्रीं क्रौ यं रं लं शं शं हं हंसः सोहम अस्य सूर्य नारायण सपरिवार यन्त्रस्य बांगमनस् त्वक्षुः श्रोत्र जिह्वा ग्राण पाणि पाद पायोपस्थाने इहय इति प्राणान् प्रतिष्ठाप्य यः प्राणतो निमिषतो महित्वा विधेम इति मन्त्रं त्रिवारं पठेत ॐ मनो ज्योतिर्जुभदामाज्यस्य बृहस्पतिर्यज्ञमिमन्थनो त्वरिष्ठम् यज्ञङ् समिमन्धधातु विश्वेदेवास इह मादयन्तामोम् प्रतिष्ठ सुप्रतिष्ठा प्रतिष्ठा इत्युक्त्वा संस्कारसिद्धये पञ्चदशप्रणवावृत्तिः कृत्वा अनेन सूर्यनारायण सपरिवारयन्त्रस्य गर्भाधानादिपञ्चदशसंस्कारान् सम्पादयामि इति वदेत् ततः ॐ यन्त्रराजाय विद्महे महायन्त्राय धीमहि तन्नो यन्त्रः प्रचोदयात् इति अष्टोत्तरशतम् अभिमन्त्र्य मूलदेवताम् ध्यात्वा मूलेन मूर्तिम् प्रकल्प्य आवाहयेत् तद्यथा अक्षतानादाय ॐ देवेशभक्तिसुलभ परिवारसमन्वित यावत्त्वाम् पूजयिष्यामि तावद्देव इहावः मूलं पठित्वा ॐ भूर्भुवः स्वः श्रीसूर्यनारायणाय नमः इहागच्छ इह तिष्ठ इति आवाहनम् ज्ञानाद्दुर्मनस्त्वाद्वा साधनस्य च यद्यपूर्णम् तदाप्य तदाप्यभिमुखो भव ॐ सूर्यनारायणाय नमः इह सम्मुखो भव इति सम्मुखीकरणम् ॐ यस्य दर्शनमिच्छन्ति देवाः स्वाभीष्टसिद्धये तस्मै रिते परमेशाय स्वागतम स्वागतम चते मूलं पठित्वा ओम भूर्भुवः स्वः श्री सूर्य नारायणाय नमः सुस्वागतम समर्पयामि इति सर्वत्र ओम देवदेव महाराज प्रियेश्वर प्रजापते आसनं दिव्य मीशानो दास्यहं परमेश्वरा इत्यासनम, इत्यासनम दत्वा करौ वध्वा प्रार्थयेत् ओम स्वागतम देव देवेश मद्भाग्या त्वमिहागतः प्राकृतम त्वमदृष्ट्वा माम बालवत् परिपालय इति प्रार्थयित्वा पाद्यादि पूजनम् कुर्यात् अथ पाद्यादि पूजनम् ओम यद्भक्तिलेश संपर्कात परमानन्दसम्भवः तस्मै ते चरणाब्जाय पाद्यम् शुद्धाय कल्पये इति अर्घ्योदकेन पाद्यम् दद्यात् ॐ देवानामपि देवाय देवानाम् देवतात्मने आचामम् कल्पयामीश शुद्धानाम् शुद्धिहेतवे इत्याचमनम् ॐ तापत्रयहरं दिव्यं परमानन्दलक्षणं तापत्रयविमोक्षाय तवार्घ्यम् कल्पयाम्यहम् इति अर्घ्योदकेन अर्घ्यं दद्यात् ओम् सर्वकालुष्यहीनाय परिपूर्णसुखात्मने मधुपर्कमिदं देव कल्पयामि प्रसीद मे इति मधुपर्कम् ॐ उच्छिष्टोऽप्यशुचिर्बापि यस्य स्मरणमात्रतः शुद्धिमाप्नोति तस्मै ते पुनराचमनीयकम् इत्याचमनीयम् ओम् स्नेहम् गृहाणस्नेहेन लोकनाथमहाशय सर्वलोकेषु शुद्धात्मन् ददामि स्नेहमुत्तमम् इति सुगन्धतैलम् ओम् पयोष्णी पयोष्णीनर्मदा जलैः स्नापितोऽसि मया देव तथा शान्तिं कुरुष्व मे इति जलस्नानम् ॐ पयोदधिघृतम् चैव मधु च पञ्चामृतं मया मयानीतम् स्नानार्थं प्रतिगृह्यताम् इति पञ्चामृतेन पुनः जलस्नानम् च कारयेत् ॐ सर्वभूषादिके सौम्ये लोकलज्जानिवारणे मयैवापादिते तुभ्यम् वाससी प्रतिगृह्यताम् इति रक्तवस्त्रम् ओम् नवभिः स्तन्तुभिर्युक्तम् त्रिगुणम् देवतामयम् उपवीतम् चोत्तरीयम् गृहाण परमेश्वर इति यज्ञोपवीतम् स्वभावसुन्दराङ्गाय सत्या सत्याश्रयायते भूषणानि विचित्राणि कल्पयामि सुरार्चित दक्षहस्ताङ्गुष्टस्पृष्टानामिकयात्मिकया मुद्रया भूषणानि दद्यात् ओम् चन्दनं दिव्यं दिव्यम् सुमनोहरं सुमनोहरम् विलेपनम् चन्दनं प्रतिगृह्यताम् अङ्गुष्ठकनिष्ठा मूललग्ने गन्धमुद्रा इति गन्धम् अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ताः शुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर सर्वाङ्गुलीभिर्दद्यात् इति अक्षतान् माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया नीतानि पुष्पाणि गृहाणपरमेश्वर तर्जन्यावङ्गुष्ठमूलग्ने पुष्पमुद्रा इति पुष्पम् एवम् पुष्पान्तम् पूजयित्वा देवाज्ञया प्रयोगोक्त आवरणपूजाम् कृत्वा धूपादिपूजनम् कुर्यात् अथ धूपादिपूजनम् ओम् वनस्पतिरसोद्भूतो गंधाड्यो गंध उत्तमः आघ्रेयः सर्वदेवानाम् धूपोऽयम् प्रतिगृह्यताम् मूलम् पठित्वा ओम् भूर्भुवः स्वः साङ्गाय सपरिवाराय सवाहनाय सायुधाय श्रीसूर्यनारायणाय नमः धूपम् समर्पयामि इति सर्वत्र तर्जनीमूलयोः अङ्गुष्ठयोगे धूपमुद्रया नाभिदेशतः ताम् धूपयित्वा देवस्य वामभागे धूपपात्रम् निधाय शङ्खजलम् उत्सृजेत् इति धूपम् ततः दीपपात्रम् गोघृतेन आपूर्य मन्त्राक्षरतन्तृभिर्वर्तीः निक्षिप्य प्रणवेन ओम् प्रज्वाल्य घण्टाम् वादयन् नेत्रादिपादपर्यन्तम् दीपम् प्रदर्शयेत् ओम् सुप्रकाशो महादीपः सर्वतस्तिमिरापहः स बाह्याभ्यन्तर्ज्योतिर्दीपोऽयम् प्रतिगृह्यताम् मूलम् पठित्वा ओम भूर्भुवस्वः संगायस परिवाराय सहैव दायश्वक्तिकाय श्री सूरी नारायणाय नमः दीपं समर्पयामि इति पठित्वा देवस्य दक्षिणभागे निधाय शंखजलं उत्सृज्य मध्यमांगुष्ठलग्ने दीपमुद्रां प्रदर्शयेत् ततो देवस्य अग्रे देवदक्षिणा तो दोवा जलेना चतुश्चतुरश्र मण्डलम् कृत्वा स्वर्णादिनिर्मितम् भोजनपात्रम् संस्थाप्य तन्मध्ये षड्रसोपेतम् विविधप्रकारम् नैवेद्यम् निधाय ॐ ह्रीम् नमः इति अर्घ्यजलेन प्रोक्ष्य मूलेन संवीक्ष्य अधोमुखदक्षिणहस्तोपरि तादृशम् वामम् निधाय नैवेद्येन आच्छाद्य ॐ यम् इति वायु बीजेन षोडशधा संजप्य वायुना तद्गत दोषा संशोष्य ततो दक्षिणकर्तले तत्पृष्ठलग्न वामकर्तल कृत्वा नैवेद्यम प्रदर्श्य ओम रम इति वन्नी बीजेन षोडशवार संजप्य तदुत्पन्ना तद्दोषं तत दग्ध्वा ततो वामकर्तले ओम बम इति अमृतबीज विचित्य तद् पृष्ठलग्नं दक्षिणकरतलं कृत्वा नैवेद्यं प्रदर्शय ॐ बम इति सुधाबीजं षोडशवारं संज्य तदुत्थामृतधारया प्लावितं विभाव्य मूलेन प्रोक्ष्य धनुमुद्रां प्रदर्शय मूलेन अष्टधा अभिमन्तरीय गंधपुष्पाभ्यां संपूज्य देवस्योद्गतं तेजः स्मृत्वा ङ्गुष्ठेन नैवेद्यपात्रम् स्पृष्ट्वा दक्षिणकरेण जलम् गृहीत्वा ॐ सत्पात्रसिद्धम् सुहविर्विविधानेकभक्षणम् निवेदयामि देवेश सानुगाय गृहाण तत् मूलम् पठित्वा ॐ भूभुवः स्वः साङ्गायसपरिवाराय सायुधाय सुशक्तिकाय श्रीसूर्यनारायणाय नमः नैवेद्यं समर्पयामि इति भूतले देवदक्षिणे जलं क्षिप्त्वा वामहस्तेन अनामामूलयोः अङ्गुष्ठयोगे ग्रासमुद्रां प्रदर्शयेत् इति नैवेद्यम् ॐ नमस्ते देवदेवेश सर्वतृप्तिकरम् परम् परमानन्दपूर्णम् त्वम् गृहाणजलमुत्तमम् इति जलम् उच्छिष्टोऽप्यशुशिब्बापि यस्य स्मरणमात्रतः शुद्धिमाप्नोति तस्मै ते पुनराचमनीयगम् इति आचमनं दत्वा मूलेन गण्डूषार्थम् जलं दद्यात् ॐ पूगीफलम् महद्दिव्यम् नागवल्लीदलैर्युदम् हेलाचूरणादिकैर्युक्तम् ताम्बूलम् प्रतिगृह्यताम् इति ताम्बूलम् ओम इदं फलम् मया देवस्थापिदं पुरतस्तवा ते नमे सफला भाप्तिर् भवे जन्मनि जन्मनि इति फलम् ओम कदली गर्भसंभूतं कपूरं चो प्रदीपदं आरार्तिक्यमहं गुरवे पश्यमे वरदो भव इति कपूरार्तिक्यम ओम यानि गानि जपपाणि जन्मांतर कृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षणा पदे पदे यदि सप्तप्रदक्षिणां कृत्वा ओम प्रपन्नम् पाहि मामीशः ভীতं मृत्युग्रहार्णवत् इति वदन षष्टाङ्गं प्रणमेत ओम नानासुगन्धपुष्पाणि यथाकालोद्भवानि च पुष्पाञ्जलिं मया दत्तं गृहणाण परमेश्वरः इति पुष्पाञ्जलिः यदि पुष्पाञ्जलिं दत्त्वा ततः स्तुतिपाठेना स्तुत्वा बद्धाञ्जलिः प्रार्थयेत् तद्यथा ॐ ज्ञानतो ज्ञानतो वाथ यन्मया क्रियते शिवम् मम कृत्यमिदम् सर्व मिति देव क्षमस्व मे अपराधसहस्राणि क्रियन्ते हर्निशम् मया दासोऽयमिति माम् मत्वा क्षमस्व परमेश्वर अपराधो भवत्येव सेवकस्य पदे पदे कोपरः सहताम् लोके केवलम् स्वामिनं विना भूमौ स्खलितपादानाम् भूमिरेवावलम्बनम् त्वयि जातापराधानाम् त्वमेव शरणं शिव इति बद्धाञ्जलिः सम्प्रार्थ्य ॐ यदुक्तं यदि भावेन पत्रम् पुष्पम् फलम् जलम् निवेदितम् च नैवेद्यं गृहाणा माम् नुकम्पय इति पठित्वा देवस्य दक्षिणकरे पूजा अर्पण जलं ततो माला मादाय सर्व देवोपयोगी पद्धति मार्गेणा मालायाह संस्कारान् कृत्वा अशक्तस्य ॐ ह्रीं मलय मले महामाये सर्वशक्तिस्वरूपिणी चतुर्वर्गस्पय्यस्तस्तस्मानमेसिद्धिदा भव इति मालां संप्रार्थ्य ओम अविघ्नं गुरुमालेत् त्वं सर्वकार्येषु सर्वदा इति मन्त्रणा हस्ते दक्षिणहते मलामादा हृदय धारय मध्य मध्यमंगुम्यपर्वि संस्थाप्य ज्येष्ठाग्रेण भ्रामि एकग्रचि मंत्र स्मरन यहाशक्ति प्रातः कालमार मध्यम दिन यूलमंत्र जपेमे सपा कार्या नतु न्यूनाधिकाः ततो जपन्त ॐ त्वम् मले सर्वदेवानाम प्रीतिदा शुभदा मम शुभं कुरुश्वमे भद्र यशो वीर्यं च सर्वदा तेन सत्येन सिद्धिम देहि मादर नमोस्तुते ॐ ह्रीं सिद्धये नमः इति मालाम शिरसि निधाय गोमुखेम रहस्ये स्थापयेत् नाशुचिः स्पर्शयेत् नान्यस्मै दद्यात् अशुचिस्थाने न निधापयेत् स्वयोनिवद्गुप्ताम् कुर्यात् ततः कवचस्तोत्र सहस्रनामादिकम् पठित्वा पुनः मूलमन्त्रोक्त ऋष्यादिन्यासं हृदयादिषडङ्गन्यासम् च कृत्वा पञ्चोपचारैः सम्पूज्य पुष्पाञ्जलिं च दत्त्वा जपार्पणम् कुर्यात् तद्यथा अर्घ्योदकेन चुलुकमादाय ओम् गुह्यातिगुह्यगोप्ता त्वम् गृहाणस्मत्कृतम् जपम् सिद्धिर्भवतु मे देव त्वत्प्रसादा त्वयि स्थितिः इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतो जागृत्स्वप्निषुप्तितुर्यावस्थासु वाचा मनसा कर्मणा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा यत्कृतम् यत् स्मृतम् यदुक्तम् तत्सर्वम् ब्रह्मार्पणं भवतु स्वाहा मदीयम् च सकलम् श्रीसूर्यनारायणायार्पयामि ॐ तत्सत् इति ब्रह्मार्पणं भवतु इति देवदक्षिणकरे जलसमर्पणं कृत्वा कृताञ्जलिपूर्वकक्षमापनम् च पठेत् तथा च आवाहनं न जानामि न जानामि विसर्जनं पूजाभागं न जानामि त्वं गतिः परमेश्वर मन्त्रहीनम् क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे यदक्षरपदभ्रष्टम् मात्राहीनम् च यद्भवेत् तत्सर्वम् क्षम्यताम् देव प्रसीद कर्मणा मनसा वाचा त्वत्तो नान्यो गतिर्मम हन्तश्चरेण भूतानि इष्टस्त्वम् परमेश्वर अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात् कारुण्यभावेन क्षमस्व परमेश्वर प्रातर्योनिसहस्राणाम् सहस्रेषु व्रजाम्यहम् तेषु भक्तिरच्युतेस्तु सदा त्वयि गतम् पापं गतम् दुःखं गतम् दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्याच्च तव दर्शनात् दाता च भोक्ता च देवरूपमिदं जगत् देवं जपति सर्वत्र यो देवः सोऽहमेव हि क्षमस्व देवदेवेश क्षम्यते भुवनेश्वर तव पादां भुजे नित्यं निश्चला भक्तिरस्तुमे इति कृतान्जलिः प्रार्थयित्वा शंखजलमुद्रित्या देवो परिभ्रामयित्वा साधुवा साधुवा कर्मा यद्यदाचरितं मया तत्सर्वं कृपया देव गृहाणांरादनं मम इत्युचरण देवस्य दक्षिणहस्ते हस्ते जलं दत्त्वा प्राग्वद अर्घ्यं देव शिरसि दत्त्वा शङ्खम् यथा स्थानम् निवेशयेत् ततो गतसारनैवेद्यम् देवस्योच्छिष्टम् किञ्चिदुद्धृत्य ॐ चण्डांशवे नमः इति चण्डांशुम् सम्पूज्य इति उच्छिष्ट अधिकारिणे ऐशान्याम् दिशि दद्यात् तच्छेष नैवेद्यम् शिरसि धृत्वा देवभक्तेषु विभज्य स्वयम् भुक्त्वा विसर्जनं च kuriyat tad yathā गच्छ गच्छ परस्थाने स्वस्थाने परमेश्वर पूजा आराधना काले च पुनरागमनाय इति अक्षतानि क्षिप्य विसर्जनं कृत्वा ओम तिष्ठ तिष्ठ परस्थाने स्वस्थाने परमेश्वर यत्र ब्रह्मादयो देवाः सर्वे तिष्ठन्ति मे हृदि इति हृदयकमले हस्तं दत्वा स्वहृदये संस्थाप्य मानसोपचारैहि संपूज्य स्वात्मानं देवरूपं भावयन् यथा सुखं बिहरेत एवमेव विधिना जपं समाप्य सर्वदेवोपयोगी पद्धति मार्गेण तत्तत्दशांश होम तर्पण मार्जन ब्राह्मण भोजनं च कुर्यात् इति सूर्य पूजा पद्धति ही समाप्ता